शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। नमः शिवाय चान्तदेवीं सान्दिरं तजुषं दितिन्द्यं कृशकदिवोशनहं नमः शिवचान्दो नेत्रेवश्च पीतम्। त्रिजलं त्रिगुणाकारं त्रिनेत्रचक्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पितम्। त्रिशाखैः बिल्वपत्रैश्च चिदैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पितम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पितम्। सालग्रामेषु विप्रेषु तटाके वनकूपयो यजन्नकोटिसहस्राणाम् एकबिल्वं शिवार्पितम्। दन्तिकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पितम्। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। एकञ्च बिल्वपत्रैश्च कोटियज्ञं गयं लभेत महादेवैश्च पूजार्थम् एकबिल्वं शिवार्पितम्। इति श्रीबिल्वाष्टकम्। इति श्रीबिल्वाष्टकम्। कालभैरवदर्शनम् गया प्रयागौ दृष्ट्वा च एकबिल्वं शिवार्पितम्। मया सह देवेशं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पितम्। ॐ नमः शिवाय। ॐ नमः शिवाय। नमः शिवाय। नमः शिवाय। इति श्रीबिल्वाष्टकम्। इति श्रीबिल्वाष्टकम्। उमया सह देवेशं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पितम्। उमया सह देवेशं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पितम्। कोटिसहस्रेषु
अश्वमेधशतानि च कोटिकन्या प्रदानेन एकबिल्वं शिवार्पितम् एकं च बिल्वपत्रैश्च कोटियज्ञफलं लभेत महादेवैश्च पूजार्थम् एकबिल्वं शिवार्पितम् इति श्रीबिल्वाष्टकम् इति श्रीबिल्वाष्टकम् इति श्रीबिल्वाष्टकम् ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय इति श्रीबिल्वाष्टकम् इति श्रीबिल्वाष्टकम् इति श्रीबिल्वाष्टकम् इति श्री